श्रीलक्ष्मीहृदयस्तोत्रम् अस्य श्रीमहालक्ष्मीहृदयस्तोत्रा महामन्त्रस्य भार्गवऋषिः ऋषिः अनुष्टुपादिनाछन्दासी आत्यादि श्रीमहालक्ष्मीदेवता श्रीं बीजं ह्रीं शक्तिः ऐं कीलकं श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः ओम आयम श्रीम अंगुष्ठा नमः ओम ह्रीम तर्जनी नमः ओम क्लीम मध्यवा नमः ओम श्रीम अनामिका नमः ओम ह्रीम कनिष्ठिका नमः ओम क्लीम करतलकरप्रस्ता नमः अंगन्यासः ॐ श्रीं हृदयाय नमः ॐ ह्रीं विष्णु वामाङ्कसंस्थितायै शिरसे स्वाहा ॐ ऐं श्रीमत्सौभाग्यजनन्यै शिखायै वषट् ॐ श्रीं विज्ञानसुखदात्र्यै कवचाय हुं ॐ ह्रीं समस्तसौभाग्यकर्त्रे नेत्रत्रयाय औषट् ॐ ऐं समस्तभूतान्तरसंस्थितायै अस्त्राय फट् ॐ श्रीं ह्रीं क्लीं ऐं स्वाहा ध्यानं पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तां गदान्वितां लक्ष्मीं ध्यायेत्त्वमन्त्रेण स भवेत् पृथिवीपतिः मातुलुङ्गं गदां खेटं पानौ पात्रं च बिभ्रती नागलिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनी विष्णुस्तुतिपरां लक्ष्मीं स्वर्णवर्णां स्तुतिप्रियां वरदाभयदां देवीं वन्दे त्वां कमलेक्षणे हस्तद्वयेन कमले, कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां महालक्ष्मीं विचिन्तयेत् कौशेयपीतवसनाम् अरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यच्छतार्कसदृशीं परमाङ्कसंस्थां ध्यायेत् विधीषणतपादयुगां जनेत्रीं ॐ वन्दे लक्ष्मीं प्रहसितमुखीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्थाम् श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहां स्मरामि नित्यं देवेशी त्वया प्रेरितमानसा त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीं समस्तसम्पत्सुखदां महाश्रियम् समस्तसौभाग्यकरीं महाश्रियं समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियं विज्ञानसम्पत्सुखदां सनातनीं विचित्रवाग्भूतिकरीं मनोहराम् अनन्तसम्मोदसुखप्रदायिनीं नमाम्यहं भूतिकरिं हरिप्रियाम् समस्तभूतान्तरसंस्थिता त्वं समस्तभोक्त्रीश्वरी विश्वरूपे तन्नास्ति यत्त्वद्यतिरिक्तवस्तु तत्पादपद्मं प्रणमाम्यहं श्री दारिद्रदुःखौ गतमोपहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषं च मां श्रीः अम्बप्रसीदकरुणासुदयार्द्रदृष्ट्वा मां त्वत्कृपाद्रविनगेहमिमं कुरुष्व आलोकय प्रणतहृद्गतशोकहं त्वत्पादपद्मयुगलं प्रणमाम्यहं श्री शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै धात्र्यै नमोऽस्तु समृद्धिदायै शक्त्यै नमोऽस्तु शशिशेखरसंस्तुतायै रत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोस्तु भवसागरतारका मधुसूदनवल्लभायै लक्ष्मै नमोस्तु, नमोस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु शिवसिद्धिसुपूजितायै धृत्यै नमोस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोस्तु, नमोस्तु दिविदेवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै धात्रे नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै सुतीव्रदारित्र्यविधुक्कहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै सर्व जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्ग्री जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः जयतु जयतु देवी देवसङ्गाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयत जयत सत्याभूता जयत जयत रस्था जयत जयत शुद्धा शुद्ध शुद्धजाबूनदाभा जयत कांति भाईतांगी जयत जयत शाता शीघ्रगच सौम्ये यस्या कलाया कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते लिलेखनितिले विधिर्ममलिपिं विसृजान्तरं त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तरफले स्फुटं कमलवासिनि श्रीरिमा समर्पय स्वमुद्रिकां सकलभाग्यसंसूचिकां कलया ते यथा देवि जीवन्ति सचराचराः तथा सम्पत्करे लक्ष्मी सर्वदा सम्प्रसीद यथा विष्णुर्ध्रुवे नित्यं स्वकलां सम्यवेशयत् तथैव स्वकलां लक्ष्मी सम्यक् समर्पया सर्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशितां मुदास्तां मत्पाले परमपदलक्ष्मीस्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मे नयनयोः वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियः श्वेतद्वीपे निवसतु कलामेस्तु करयोः तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकलावसेत् सूर्या चन्द्रमसौ यावद्या वल्लक्ष्मीपतिः श्रिया सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीर्महालक्ष्मीस्त्वत्कला मयि तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदामेस्तु त्वत्कला मयि संस्थिता अलक्ष्मीं हरतु शिभ्रं तमः सूर्यप्रभायधा वितनोतु मम श्रेयस्त्वत्कला मयि संस्थिता ऐश्वर्यमङ्गलोत्पत्तिः त्वत्कलायां निधीयते मयि तस्मात् मृतार्थोऽस्मि पात्रमस्मि स्थितेस्तवा भवदा भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते पुनासि मां त्वत्कलयैव यस्मात् अतः सामग्र अतः समागच्छ ममाग्रतस्त्वं परं पदं श्रीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादिलक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मीः समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकया सत्यलोकस्थिते लक्ष्मीस्त्वाम् ममागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपादृष्टिसुधया सततं मां विलोकया रत्नगर्भस्थिते लक्ष्मीपरिपूर्णहिरन्मयी समागच्छ समागच्छ स्थित्वा शु पुरतो ममा स्थिरा भव महालक्ष्मीर्निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्नहृदया भव श्रीधरे श्रीमहाभूते त्वदन्तस्तः महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय वसुन्धरे श्रीवसुधे वसुधोऽकृपां मयि त्वत्कुक्षिगतसर्वस्वं शीघ्रं मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगत हेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी मे पुरा न जाने परमं रूपं मातर्मे सम्प्रदर्शय आविर्भवमनोवेगात् शीघ्रमागच्छ मे पुरः मा वत्स कामं गौरिव रक्ष देवि शीघ्रं समागच्छ धरणिगर्भसंस्थिते मातस्त्वद्भृत्य भृत्योऽहं मृगये त्वां कुतूहलात् उत्तिष्ठ जागृहित्वं मे समुत्तिष्ठ अक्षयान् हेमकलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समुदृत्य ममाग्रतः समुन्नतानना भूत्वा समादेहितरान्तरात् मत्सन्निधिं समागच्छ मदाहितकृपारसात् प्रसीदश्रेयसां दोग्रिलक्ष्मीर्मे नयनाग्रतः अत्रोपविशलक्ष्मीस्त्वां स्थिरा भवहिरण्मयी सुस्थिरा भव सम्प्रीत्या अनियत्वं त्वं तथा देवी निधीन्मे सम्प्रदर्शया अध्यक्षणेन सहसा दत्त्वा संरक्ष मां सदा मयि तिष्ठ तथा नित्यं यथेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवी महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मीशुद्धजाम्बूनदप्रभे प्रसीद पुरतः स्थित्वा प्रणतं मां विलोकया लक्ष्मीर्भुवं गताभासि यत्र यत्र हिरण्मयि तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय क्रीडसे बहुधा भूमौ परिपूर्णा कृपामयी, मम मूर्धनि देहस्तमविलम्बितमर्पया फलद्भाग्योदये लक्ष्मीसमस्तपुरवासिनी प्रसीद मे महालक्ष्मीपरिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समाश्रिते विभवैर्विविधैर्युक्ते समागच्छ बलान्विते समागच्छ समागच्च ममाग्रे भव सुस्थिरा करुणारसनिशन्दनेत्रद्वयविशालिनी सन्निधस्वमहालक्ष्मी त्वत्पानिं मम मस्तके करुणासुधया मां त्वमभिषिं स्थिरं कुरु सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते स्थित्वा शुपुरतोमेत्य प्रसादेन भयं कुरु सादरं मस्तके हस्तं मम त्वं कृपयार्पय सर्वराजगृहे लक्ष्मीस्त्वत्कला मयि तिष्ठतु आद्यादिश्रीर्महालक्ष्मीर्विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं प्रसीद मे महालक्ष्मी अचला भव सम्प्रीत्या सुस्थिरा भवमाद्गृहे यावत्तिष्ठन्ति वेदाश्च यावत्त्वन्नामतिष्ठति यावद्विष्णुश्च यावत्त्वं तावर्कुतु कृपां मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दया मय्येन वर्धतामभिवर्धताम् यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं त्रिविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुवा तथा मद्भवने तिष्ठ स्थिरं त्रिविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणस्त्वमपि नित्यमुभौ तथैव तौ तिष्ठतां हृदि ममापि दयावती श्री विज्ञानवृद्धिं हृदये कुरु श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः दया सुवृद्धिं कुरुतां मयि श्रीः सुवर्णवृद्धिं कुरु मे गृहे श्रीः न मां त्यजे त्यजेताश्रितकल्पवल्ली थ्या सद्भक्तिचिन्तामनिकामधेनो विश्वस्य मातर्भवसुप्रसन्ना गृहे कलत्रेषु च पुत्रवर्गे आद्यादिमाये त्वमजाण्डबीजं त्वमेव साकारनिराकृतिस्त्वं त्वया चित्रं चरितं तव देवि विष्णो ब्रह्मरुद्रादयो देवा वेदाश्चापि न शक्नुयुः महिमानं तव स्तोतुं मन्दोहं शक्नुयां कथम् अम्बत्वद्वत्सवाक्यानि सूक्ता सूक्तानि यानि च दानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरं भवतीं शरणं गत्वा कृतार्थां नुः पुरातनाः इति संचित्य मनसा त्वामहं चरणं प्रजे अनन्तानित्यसुखिनः त्वद्भक्तास्त्वत्परायणाः इति वेदप्रमाणाद्धिदेवित्वां शरणिं शरणं प्रव्रजे तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति संचित्य संचित्य प्राणान् सन्धारयाम्यहं त्वद्वदधीनस्त्वहं मातस्त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामस्यां तावद्देहि दयानिधे क्षणमात्रं न शक्नोमि जीवितुं त्वत्कृपां विना न जीवं तीह जलजा जलं त्वक्त्या जलग्रहां यदा हि पुत्रवात्सल्या जननी प्रस्नुतस्तनी वत्सं त्वरितमागत्य सम्प्रीणयति वत्सला यदि स्यां तव पुत्रोऽहं माता त्वं यदि मामकी दयापयोधरस्तन्यसुधाभिरविषिञ्च मां मृग्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मितिः पापिनामहमेवाग्रो दयालूनां त्वमग्रणीः दयानीयो मदन्योऽस्ति तव क्रोत्र जगत्प्रये विधिनाहं न स्पृष्टश्चेन्नः स्यात्तव दयालुता आमयो वा न स्पृष्टश्चेधौषधस्य वृधोदया कृपा किं ते अहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देवि दयानिधे दे। मातापिता त्वं गुरुसद्गतिश्रीः त्वमेव सञ्जीवनहेतुभूता अन्यं न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्ये आद्यादिलक्ष्मीभवसुप्रसन्ना विशुद्ध विज्ञान अज्ञान हंत्री त्रिगुणाति प्रज्ञाननेत्री भवसुप्रसन्ना अशेषवागार मलापहंत्री नव नवंपुवाग्रदाय मेहजिह्वाग्रसुरंग नर्तक्रसन्न वे श्री समस्तसंपत्सुव विराजना समस्त भासमना विष्णु प्रिय दीप्यम वग्देवता मे नयने प्रसन्ना सर्वप्रदर्शे सकलार्थते व प्रभासुलान्यदोघ्री सुवर्ण दें सुमुखी श्री हिरन्मयी मे नयने प्रसन्ना स सर्वाताजगत्सूतिरीपंत्री सर्वोनतां सुमुखी श्री हिरणी मे नयने प्रसन्ना समस्त विघ विनाशकारिण समस्त भक्ने विचक्षण अनतौभाग्यसुख प्रदाय हिरणी मे नयने प्रसन्ना देवि प्रसीददयनीयतमाय मह्यं देवादिनाथ भवदेव गणाभिवन्दे मातस्तदैव भव सन्निहितादृशोऽर्मे पत्या समं मम मुखे भव सुप्रसन्ना मावत्सभीरभयदानकरोऽर्पितस्ते मलौ ममेति मैदीनदयानुकम्पे मातः समर्पयमुदा करुणा कटाक्षं माङ्गल्यभिजमीह नः सृज जन्म मातः कटाक्ष मनस्तु चिन्तामनिः करः सुरतरुः सदा नवनिधिस्त्वमेवेन्दिरे भवेत् तव दयारसो मम रसायनं चान्वं मुखं तव कलानिधिर्वविधवाञ्छिदात्तप्रदं यथा रसस्पर्शनतो यसोऽपि सुवर्णता स्यात्कमले तधा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलनामपि मङ्गलत्वं देहीति नास्तीति वच्छप्रवेशाद्भीतो रमे त्वां शरणं प्रपद्ये अतः सदास्मिन्न सदास्मिन्नभयप्रदात्वं सहैव पत्या मयि सन्निधेहि कल्पद्रुमेन मणिना सहितासुरम्या श्रीस्ते कलामयि रसेन रसायनेना आस्तां यतो मम च दृक्षिरपानिपादौ स्पृष्टा सुवर्णपुषुः स्थिरजङ्गमास्युः आद्यादिविष्णोः स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निदेही आद्यादिलक्ष्मी त्वदनुग्रहेणां पदे पदे मे निधिदर्शनं स्यात् आद्यादिलक्ष्मी हृदयं पठेद्यः स राज्यलक्ष्मीमचलां तनोति महादरिद्रोऽपि भवेद्धनाढ्यः तदन्वये श्रीः स्थिरतां प्रयाति अस्य स्मरणमात्रेण तुष्टा स्वाद्विष्णुवल्लभा तस्याभीष्टं तदत्याशुतं पालयति पुत्रवत् इदं रहस्यं हृदयं सर्वकामफलप्रदं जपः पञ्चसहस्रं तु पुरश्चरणमुच्यते त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठेत् शृणुयाद्वापि स याति परमां श्रियं महालक्ष्मीं समुद्दिश्य निशिभार्गववासरे इदं श्रीहृदयं जप्ता पञ्चवारं धनी भवेत् अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयं नरेन वाथवा नार्यालक्ष्मीहृदयमन्त्रिते जले पीते च तद्वंशे मन्दभाग्यो न जायते य आश्विने मासि च शुक्लपक्षे रमोत्सवे सन्निहिते च भक्त्या पटेत्तदैकोत्तरवारवृद्ध्या लभेत् स सौवर्णमयीं सुवृष्टिम् ये कबत्तियां न भामे विशुद्धती हिस्पत्तिवार जापी संबंध भाग्योपी रमाकटाक्षात भवेत सहस्राक्षा चतादी कस्त्री ही श्रीशांग्रिबक्तिम हरिदासदासयम गुरो गुरोस्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातः परमं पदं श्रीः पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विदार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे देवि पुनः पुनस्त्वं वादार्थसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगं पौत्राब्दिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्म जन्म सुवर्णवृद्धि मे गृहे श्री सुधान्यवृद्धि कुृे श्री कल्याणि गृह श्री विभूतिवृद्धि मे गृह श्री ध्यालक्ष्मी प्रहसी मुखी कॉटिबालाक भूषण बरवरबरां भूषणाढ़ोभां बीजापुरं सरसिजयुगं बिभ्रतीं स्वर्णपात्रं भद्रायुक्तां मुहुरभयदां मह्यमप्यच्युतश्रीः इति श्री अधर्वनरहस्ये श्रीलक्ष्मीहृदयस्तोत्रं सम्पूर्णम्